नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सत्यम्। इदानीं येङि पररूपम् इति खलु? वासुप्यापिशलेः इति पर्यन्तं समभवत्। इदानीं येङि पररूपम् इति। येङि पररूपम् इति द्विपदात्मकं सूत्रं वर्तते। द्विपदात्मकं सूत्रम् अत्र उपसर्गादृतिदातौ इति सूत्रं ऋति इति त्यक्त्वा, ऋति इति पदं त्यक्त्वा सम्पूर्णम् अनुवर्तते। तथा च उपसर्गात् धातौ इत्यस्ति। एवम् आद्गुणः इति सूत्रेण आत् इति च अनुवर्तते। तथा च आत् इति तु उपसर्गादित्यस्य विशेषणं भवति। यदा विशेषणं भवति येन विधिस्तदन्तस्य इति परिभाषया तदन्तविधिः भवति। तदा च अवर्णान्ताद् उपसर्गात् इति लभ्यते। एवं येङि इति पदं येङि इति पदं धातौ इत्यस्य विशेषणं भवति। सप्तम्यन्ततया येङ् इति पदस्य ग्रहणात् विशेषणत्वात् यस्मिन् विधिस्तदादावल्ग्रहणे इति आदौ इति लभ्यते। तथा च येङादौ धातौ परे इति पररूपम् इति सूत्रे वर्तते। अनन्तरम् एकपूर्वपरयोः इति अधिकारसूत्रं वर्तते। तथा च एवं सूत्रार्थः सम्पद्यते। अवर्णान्तादुपसर्गात् येङादौ धातौ परे पररूपम् एकादेशः स्यात् इति। अस्य उदाहरणं भवति प्रयेजते इति। येजते इति येजृदीप्तौ इति वा येजृकम्पने इति वा भवति। येजृदीप्तौ इति स्वीकरोतु। येजृदीप्तौ येजते इति रूपं भवति। तदा यद्यपि येजृकम्पने इत्युक्ते परस्मैपदी धातु भवति। सः येजति इति रूपं सिद्ध्यति। भवतु येजृदीप्तौ येजते इत्यस्ति। येजते प्रयेजते इति। तत्र पररूपं नाम प्र इत्यत्र रेपोत्तर अकारस्य एवं येजते इत्यत्र एकारस्य च पररूपं नाम परे विद्यमानम् एकारः परे विद्यमानः एकारः वर्तते। तथा च एकारः एव आगत्य प्रेजते इति रूपं सिद्ध्यति। एवमेव उपोषति इति। उषदाहेति दहनं करोति इत्यर्थः। तत्र उपोषति उषति इति अवस्थायां तत्र पररूप उपओषति इति। तत्र ओषति इत्यवस्थायां तत्र किं भवति? पररूपमागत्य उपोषति इति रूपं। यद्यपि अत्र सर्वत्रापि वृद्धिरेचि इति सूत्रेण वृद्धिः प्राप्ता, परन्तु प्राप्तायाः वृद्धेः अपवादः भवति। इदम् अपवादेन पररूपम् आगच्छति। तथा च अत्र पररूपम् अनेन सूत्रेण अपवादसूत्रेण आगच्छति इति। एतत् सर्वम् अभवत्। अत्र कञ्चित् विशेषं वक्ति, कञ्चन विशेषं वक्ति। यथा उपसर्गादृतिदातौ इत्यत्र उपसर्गादृति इति एकं सूत्रं, धातौ इति अपरं सूत्रम् इति योगविभागेन व्याख्यानं कृतं। तद्वत् अत्रापि किञ्चित् तद्वदेव, परन्तु कञ्चन विशेषं वक्ति। किमिति तत्र पश्यामः। इदानीम् अत्र किं वक्ति? वासुप्यापिशलेः इति सूत्रेण वासुपि इति अत्र अनुवर्तते इति। अस्मिन् सूत्रेपि तस्य वासुपि इति पदद्वयम् अनुवर्त्य व्याख्यानं कर्तव्यम् इति वक्ति। एवं सति तर्हि किं स्यात्? यदि वासुपि इति सूत्रस्य अर्थात् वासुपि इति पदद्वयम् अनुवर्तते चेत् तदा किं भवति इत्युक्ते पश्यतु। तदानीं सूत्रार्थ यद्यपि अत्र उपसर्गात् येङि पररूपम् इत्यत्र किम् उक्तवन्तः? अवर्णान्ताद् उपसर्गात् येङादौ धातौ परे पररूपम् एकादेशः। येङादौ धातौ इत्येव उक्तवन्तः। तत्र सुब्धातुः वा अथवा असुब्धातुः वा इति नोक्तवन्तः।
तथा च सर्वत्रापि पररूपं भवति इति अनेन सूत्रेण अवगन्तुं शक्यते। तथा च किं स्यात् तदा सूत्रार्थः अतः तत्र सुब्धातावपि पररूपं स्यादिति। सुब्धातावपि पररूपं स्यादित्युक्ते तर्हि किं स्यात् तत्र नित्यतया पररूपं स्यात्। सुब्धातु कुत्र उप एडकीयति इत्यादिषु तत्र उप एडकीयति इत्यवस्थायां नित्यतया तत्र पररूपं स्यात्। परन्तु तत्र नित्यतया पररूपं न इष्टं वर्तते तत्र, अपि तु वैकल्पिकम् इष्टं वर्तते। अतः किं करोति वासुपि इति सूत्रम् अनुवर्त्यते तत्र। यदि वासुपि इति सूत्रम् अनुवर्तयामः तर्हि किं स्यात् तदा सूत्रार्थः अवर्णान्ताद् उपसर्गात् येङादौ सुब्धातौ परे पररूपं वा स्यात्, पररूपम् एकादेशः वा स्यात् इति सूत्रार्थः सम्पद्यते। एवं सति येङादौ सुब्धातौ परे इति यदि वदामः तर्हि प्रेजते इत्यत्र पररूपं न स्यात्। कुतः येङि पररूपम् इति सूत्रे तावत् सुब्धातौ परे पररूपम् इत्युक्तवन्तः, परन्तु प्रायेजते इति यद् येजते इति यः धातुः वर्तते सः धातुः न सुब्धातुः वर्तते। अतः तत्र न स्यात्। अतः अत्र किञ्चित् कञ्चन विशेषं वक्ति। किमित्युक्ते वासुपि इति अनुवर्तते, परन्तु वाक्यभेदेन व्याख्यानं क्रियते इति। वाक्यभेदेन व्याख्यानं क्रियते इत्युक्ते तत्र कथमित्युक्ते पश्यतु, येङि पररूपम् इति प्रथमं वाक्यं। तस्य सूत्रस्य कः अभिप्रायः इत्युक्ते अवर्णान्ताद् उपसर्गात् येङादौ धातौ परे पररूपम् एकादेशः स्यात् इति एकं वाक्यम्। अनन्तरं वासुपि इति द्वितीयं वाक्यं। तत्र कथं तत्र येङि पररूपम् इति अनुवर्तते। द्वितीयवाक्ये येङि पररूपम् इति अनुवर्तते। तथा च धातौ उपसर्गात् इत्यादि सर्वमपि। तथा च द्वितीयं वाक्यं कथं भवति इत्युक्ते तदा एवं भवति, सुब्धातौ अर्थात् अवर्णान्तात् उपसर्गात् सुब्धातौ परे पररूपं वा स्यात् इति द्वितीयं वाक्यं सम्पद्यते। इदानीं तत् अर्थात् इदानीं वाक्यम् उक्त्वा अर्थात् वाक्यं भित्त्वा व्याख्यानं क्रियते इत्यर्थः। वाक्यं भित्त्वा तथा च वाक्यद्वयं सम्पद्यते। प्रथमं वाक्यं भवति अवर्णान्ताद् उपसर्गात् येङादौ धातौ परे पररूपम् एकादेशः। तत्र नित्यतया पररूपं भवति। तदर्थं तस्य उदाहरणं भवति प्रेजते, उपोषति इत्यादि। परन्तु यदा सुब्धातुः परे भवति तदा तावत् अपरं वाक्यं वर्तते। किमिति अवर्णान्ताद् उपसर्गात् येङादौ सुब्धातौ परे पररूपं पाक्षिकं स्यात्। पाक्षिकं नाम वैकल्पिकं स्यात् इत्यर्थः। तथा च इदानीं सुब्धातौ परे इत्युक्ते उप एडकीयति इत्यस्ति। एडकः नाम मेषः, राशौ भवति खलु मेषः इति। मेषः इत्युक्ते अजः। तथा च मेषः एडकः आत्मानम् इच्छति, गृहकार्यार्थं तत्र एडकम् इच्छति। तदा एडकः आत्मानम् इच्छति इति अर्थे एडकीयति इति रूपं भवति। तथा अयं धातुः सुब्धातुः वर्तते। तथा च सुब्धातौ सति तदा पररूपं विकल्पतया भवति इत्युक्तत्वात् उप एडकीयति इत्यवस्थायां यदि पररूपं भवति चेत् उपेडकीयति इति। यदा पररूपं न भवति तदा वृद्धिरेचि इति सूत्रेण वृद्धिः भवति। तथा च वृद्धौ सति उपैडकीयति इति। एवमेव ओघीयति, प्रौघीयति, प्रोघीयति इति रूपद्वयं सिद्ध्यति इत्यभिप्रायः भवतु। अनन्तरं ये च अनियोगे अनियोगे अर्थे यदा एव शब्दः परे भवति चेत् तदा अपि
पररूपं वाच्यम् इत्यभिप्रायः, पररूपं वक्तव्यम् इति। तथा च अत्र अनियोगः इत्युक्तवन्तः। अनियोगः इत्यस्य कः अभिप्रायः? अनियोगः इत्यस्य तत्र नियोगः नाम अवधारणम् इत्यर्थः। अवधारणं नाम निश्चयः इति, निर्धारः इत्यर्थः अवधारणं नाम। तथा च यत्र निर्धारणं न भवति, निश्चयः न भवति, तदा किं भवति इत्युक्ते तदा तावत् पररूपं भवति इति। तस्य उदाहरणं भवति क्वेव भोक्ष्यसे इति। पृच्छति कञ्चन पुरुषं पृच्छति क्वेव भोक्ष्यसे, कुत्र भोजनं करोति इति। तथा च तत्र वाक्यप्रयोगेनैव ज्ञायते तत्र निर्धारणं नास्ति इति। कुत्र भोजनं करोति इति यदि निर्धारणं वर्तते चेत् तर्हि कुत्र इति पृच्छति वा सः? सः पृच्छति चेत् तस्य अभिप्रायः एवं वर्तते, क्वेव भोक्ष्यसे इत्युक्ते कुत्र भोजनं करोति, अर्थात् तत्र निर्धारणं नास्ति, एव शब्दस्य निर्धारणार्थकत्वं नास्ति। अतः तत्र पररूपम् आगत्य क्वेव भोक्ष्यसे इति रूपं भवति। अनवक्लुप्तौ एव शब्दः। अनवक्लुप्तिः नाम, अवक्लुप्तिः नाम निर्धारः, अनवक्लुप्तिः नाम अनिर्धारः इत्यर्थः। अनियोगे किम्, अर्थात् निर्धारणार्थे विद्यमान एव शब्दे परे एव पररूपं भवति इति। अनिर्धारार्थे विद्यमान एव शब्दे परे एव पररूपम् इति किमर्थं वदति भवान् इत्युक्ते तवैव इति रूपम्। इदानीं किञ्चित् पुस्तकं वर्तते, कस्य इदं पुस्तकम् इति पृच्छामि, तदा भवान् वदति तवैव इति। तवैव इत्युक्ते तव एव पुस्तकमिदम् इति तत्र निर्धारः वर्तते, तव एव पुस्तकमिति। तदा निर्धारे तावत् वृद्धिः एव भवति, न तु पररूपम् इत्यभिप्रायः। अतः अनियोगे अर्थे एव तत्र पररूपं भवति इत्यभिप्रायः भवतु। अनन्तरं पररूपं केषाञ्चन शब्दानां कृते पररूपविधायकं सूत्रं नास्ति, अथापि तत्र पररूपव्यवहारः दृश्यते। तदर्थं पररूपं कथम् आगतम् इत्युक्ते तत्र वार्तिकं वक्ति। सः वार्तिकः तत्र टिसंना, अर्थात् टी इति कश्चन किञ्चित् संज्ञं वर्तते। टिसंनं कस्य भवति, टिसंनं तस्यैव पररूपं भवति इति वार्तिककारः वक्ति। अतः तत्र टी इत्युक्ते किं तत् संज्ञम् इति न जानीमः। तदर्थं टिसंज्ञाविधायकं सूत्रं वक्ति अचोन्त्यादि टी इति। अचः अन्त्यादि टी इति त्रिपदात्मकं सूत्रमिदं। तत्र अचः इति जात्येकवचनम्, अर्थात् बहुवचनार्थे एकवचनम् उक्तवन्तः। तत्र अचः इति षष्ठी विभक्तिः वर्तते, सा च षष्ठी निर्धारणषष्ठी वर्तते, निर्धारणषष्ठी। तथा च निर्धारणषष्ठी इत्युक्ते समुदायात् एकस्य पृथक्करणं निर्धारणम् इति पूर्वम् उक्तवन्तः। तथा च समुदायात् एकस्य पृथक्करणं, तथा च तत्र निर्धारणम् इति, अर्थात् अचां मध्ये इति। इन्द्रान् अर्थात् देवानाम् इन्द्रः इत्युक्ते देवानां मध्ये इन्द्रः श्रेष्ठः इति पूर्वमेव आगतं। तथा च तद्वत् अत्रापि अचां मध्ये इति। तत्र अन्त्यादि इत्यस्ति। अन्त्यादि इत्यस्य विग्रहवाक्यम् एवं भवति, अन्ते भवः अन्त्यः, अन्त्यः आदिः यस्य तत् अन्त्यादि इति। टी अन्त्यादि अर्थात् सूत्रार्थः एवं सम्पद्यते। इदानीम् अचां मध्ये यः अन्त्यः सः आदिः यस्य तत् टिसंज्ञं स्यात् इति। इदानीम् उदाहरणार्थं राजन् इति शब्दः वर्तते। राजन् इति शब्दे तावत् किं भवति, राजन् इति शब्दे तत्र अचां मध्ये यः अन्त्यः नाम राजन् इत्यत्र जकारोत्तर अकारः अन्त्यः अज्वर्णः वर्तते। स एव आदिः, अर्थात् तस्य समुदायस्य स एव आदिः, अर्थात् राजन् इत्यत्र अन् इति अस्ति, तस्य समुदायस्य आदिः नाम अकार एव आदिः भवति।
राजन् इत्यत्र विद्यमान जकारोत्तर अकार एव आदिः तस्य समुदायस्य। तथा च तादृश समुदायस्य आदिः अन् इति समुदायस्य आदिः अकारः अर्थात् अन् इति समुदायः तस्य किं भवति टी इति संज्ञा भवति, टी संज्ञं भवति इत्यभिप्रायः। एवं मनस् इत्यस्ति, मनस् इत्यवस्थायामपि मनस् इत्यत्र अस् इति यद्वर्तते तस्यैव टी संज्ञं भवति। यदा तु अज इति भवति इति स्वीकरोतु, अज इत्यस्ति, अज इत्यवस्थायां तत्र किं भवति, अज इत्यत्र अचां मध्ये यः अन्त्यः नाम जकारोत्तर अकारः स एव आदिः नाम तस्य समुदायस्य अकार एव भवति, तस्यैव टी संज्ञा भवति। यत्र हल् विशिष्टं भवति चेत् अज्वर्णः तादृशसमुदायस्य हल् विशिष्ट अज्वर्णसमुदायस्य टी संज्ञा भवति, टी संज्ञं भवति। यत्र हल् नास्ति केवलम् अच् वर्तते तत्र केवलम् अज्वर्णस्यैव टी संज्ञं भवति इत्यभिप्रायः। तथा च टी संज्ञम् उक्तवन्तः, तस्य प्रयोजनं किम् इति चेत् तत्र वक्ति शकन्द्वादिषु पररूपं वाच्यम् इति। शकन्द्वादिषु पररूपं वाच्यम् अर्थात् शकन्दु इत्यादि शब्दानां सिद्धये पररूपं वाच्यम् इत्यभिप्रायः। तच्च टेः शक अंदुः इत्यस्ति, शक अंदुः इत्यवस्थायां शकन्द्वादिषु नाम शकन्दु आदिः यस्य गणस्य अर्थात् यस्मिन् गणे शकन्दु शब्दः आदौ प्रयुक्तः तादृशगणः इत्यर्थः। तत्र शकन्द्वादि गणः नाम शकन्दु, कर्कन्दु, कुटल, कुलट, मनीषा इत्यादि तत्र वक्ति अग्रे आगच्छति। तत्र शकन्द्वादि गणे पररूपं शकन्द्वादिषु सिद्धये पररूपं वाच्यम् अर्थात् शकन्दु इत्यादि रूपाणां सिद्धये पररूपं वक्तव्यम् इत्यभिप्रायः। तथा च तत्र किं भवति रूपं शक अंदुः इत्यवस्थायां यद्यपि तत्र शक इत्यत्र ककारोत्तर अकारः अंदुः इत्यत्र अकारः विद्यते अनयोः यद्यपि अकस्सवर्णे दीर्घः इति दीर्घः प्राप्तः तस्य दीर्घस्य अपवादः भवति अयं वार्तिकः। अतः अनेन वार्तिकेन पररूपम् आगत्य शकन्दु तच्च टेः टी संज्ञा कस्य वर्तते तस्यैव पररूपं भवति। तथा च शक इत्यत्र ककारोत्तर अकारस्य टी संज्ञा वर्तते, टी संज्ञस्य किं भवति पररूपम्, अतः शकन्दुः इति रूपम्। एवमेव कर्कन्दुः, कुल अट कुलटा इति भवति। सीमन्तकेशवेशे, सीमन्तकेशवेशे सीमन्तः केशानाम् अलङ्करणादिकं करोति चेत् तस्य सीमन्तः इति वक्ति। सीमन्तः सीमन्तः इत्युक्ते सीमन्त कार्यक्रमं जानन्ति खलु, यदा गर्भवती भवति चेत् तदा सीमन्त इति षष्ठे वा अष्टमे मासे सीमन्तः प्रोक्तः। तत्र षष्ठे मासे वा अष्टमे मासे वा सीमन्तकार्यं कर्तव्यम् इति। तादृशकार्ये शेषाणाम् अलङ्कारः क्रियते तत्र तादृशकार्ये। तत्र सीमा अन्तः इत्यवस्थायां केशवेश इत्यर्थे किं भवति पररूपं भवति इत्यभिप्रायः। सीमान्तः इति अन्यः, सीमान्तः नाम तत्र अन्यः एव भवति सः। सीमान्तः इत्युक्ते ग्रामः भवति खलु, ग्रामस्य अन्तिमभागः यः भवति सः सीमान्तः भवति। ग्रामान्तरप्रदेश इत्यर्थः। ग्रामान्तरप्रदेश बार्डर् भवति खलु, अन्यस्य ग्रामस्य बार्डर् भवति चेत् इदानीं पाकिस्तान् इंडिया मध्ये भारत मध्ये बार्डर् भवति, सः सीमान्तः अस्माकं प्रदेशस्य सीमस्य अन्तभागः। तादृश अर्थे तावत् सीम अन्त इत्यवस्थायां तत्र पररूपं न भवति, अपितु तत्र दीर्घः भवति, सीमान्तः इति भवति। तदेव वक्ति तत्र सीमान्तः अन्यः इति। एवं मनीषा इत्यस्ति, मनीषा इत्यत्रापि तद्वदेव भवति इत्यभिप्रायः। मनस् ईशा इत्यत्र पररूपं, हलीशा, लाङ्गलीशा, पतञ्जलिः, पतन् अंजलिः इत्यस्ति, तत्रापि पररूपम् आगत्य पतञ्जलिः इति रूपं भवति। एवं सारङ्गः पशुपक्षिणोः, साराङ्गः अन्यः, साराङ्गः अन्यः, सारङ्गः पशुपक्षिणः, पशुपक्षी इत्यर्थे
पशुपक्षी इत्यर्थे तत्र किं भवति इत्युक्ते तत्र पररूपं भवति। सारशब्दः उत्कृष्टे अर्थे, सारो बले स्थिरांशे च न्याये क्लीबेम्बरे त्रिषु इति अमरकोशः वर्तते। साराणि अंगानि इति तस्य विग्रहः। सार अंग इति स्थिते सवर्णदीर्घे प्राप्ते अनेन पररूपं भवति इत्यर्थः। अर्थात् चातकपक्षिः, हरिणी इत्यादि अर्थः। सारङ्गः नाम कृष्णाजिनं वयं स्वीकुर्मः खलु, तस्य मृगः भवति। तत्सर्वमपि चातकपक्षी, चातके हरिणे पुंसि सारङ्गशबले त्रिषु इति अमरकोशः अपि वर्तते। एवं साराङ्गः अन्यः एव भवति, सारवद् विद्यमान अङ्गः अन्यः एव भवति इत्यभिप्रायः। एवं आकृतिगणोऽयं मार्तण्डः। यद्यपि शकन्द्वादिगणे मार्तण्डशब्दः नास्ति, तत्र पाठः नास्ति तस्य, अथापि तत्र पररूपम् आगतं वर्तते। तत् कथं पररूपं संगच्छते इति चेत् तत्र वक्ति आकृतिगणोऽयम्। आकृतिगणः नाम आकृत्या गण्यते इति आकृतिगणः इति। आकृत्य अर्थात् अस्यापि पररूपम् एव दृश्यते। पररूपम् अर्थात् शकन्द्वादिगणवत् दृश्यते, आकृत्य पररूप गणवत् दृश्यते। अतः अस्यापि शब्दस्य अत्रैव प्रश्लेषः कर्तव्यः। यद्यपि तत्र पाठः नास्ति, तथापि तत्र अस्ति इति मन्तव्यम् इत्यभिप्रायः। तथा च मार्ता अण्डः मार्तण्डः इति रूपं भवति इत्यभिप्रायः। ओत्वोष्टयोः समासेवा इति। ओत्वोष्टयोः, ओष्ट ओतुः ओष्टः, अनयोः शब्दयोः परे समासे तावत् किं भवति, पररूपं भवति इति। समासे वा विकल्पतया इत्यभिप्रायः। तथा च अवर्णान्तात् ओतु शब्दे परे ओष्ट शब्दे च परे पूर्वपरयोः अचोः अज्वर्णयोः पररूपं वक्तव्यं विकल्पतया इत्यभिप्राय। तदा स्थूल ओतुः इति। ओतुः नाम बिडालः इत्यर्थः। बिडालः, ओतुर्बिडालो मार्जारः इत्यस्ति अमरः। तथा च स्थूल ओतुः इति अवस्थायां तत्र पररूपं यदा आगच्छति स्थूलोतुः इति। विकल्पः इत्युक्तत्वात् तत्र वृद्धिः अपि भवति। यदा पररूपम् आगच्छति तदा वृद्धिं बाधित्वा पाक्षिकं पररूपं भवति। यदा तु पररूपं न भवति विकल्प इत्युक्तत्वात् तदा वृद्धिरेचि इति वृद्धिः भवति इति। तथा च स्थूलौतुः स्थूलोतुः इति रूपद्वयम्। एवं बिम्ब ओष्टः इत्यवस्थायाम् अपि, ओष्टः इत्युक्ते अधरं, तथा च बिम्ब फलवत् रक्तवर्णौ ओष्टौ इति। तदा समासः वर्तते अत्रापि। तथा च समासस्य कृतत्वात् बिम्बवत् ओष्टौ, बिम्ब ओष्टौ इत्यवस्थायां पररूपं यदा आगच्छति तदा वृद्धिं बाधित्वा, यदा पररूपं नागच्छति तदा वृद्धिः एव आगच्छति इति कृत्वा बिम्बौष्टौ बिम्बोष्टः बिम्बौष्टः इति रूपं। समासे किं, तव ओष्टः। अत्र तव ओष्टः इत्यत्र समासः न कृतः वर्तते, अतः तत्र वृद्धिः एव आगच्छति, पररूपं नागच्छति इत्यभिप्रायः। एवं तथा च एवमेव भवतु। अन्यत् सूत्रं विद्यते ओमाङ्गोष्ठ इति, तत् सूत्रं श्वः कुर्मः। अद्यालम्। व्यासाय भवनासाय शेषाय गुणराशये हृदयाय शुद्धविद्याय रूपाय जनोन्माह तपस्वाध्याय शुश्रूषा कृष्णपूजा रतं मुनिं विश्वेशमिष्टं वन्दे परिव्राट चक्रवर्ती नमः।